श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षष्ठः सर्गः। विष्णुमाल्यवद्युद्धम्। तैर्वध्यमाना देवाश्च ऋषयश्च तपोधनाः भयार्ताः शरणं जग्मुः देवदेवं महेश्वरम्। जगत्सृष्ट्यन्तकर्तारम् अजमव्यक्तरूपिणम् आधारं सर्वलोकानाम् आराध्यं परमं गुरुम्। ते समेत्य तु कामारिं त्रिपुरारिं त्रिलोचनम् ऊचुः प्राञ्जलयो देवाः भयगद्गदभाषिणः। सुकेशपुत्रैर्भगवन् पितामहवरोद्धतैः प्रजाध्यक्षप्रजाः सर्वाः बाध्यन्ते रिपुबाधनैः। शरण्यान्यशरण्यानि ह्याश्रमाणि कृतानि नः स्वर्गाच्च देवान् प्रच्याव्य सर्वे क्रीडन्ति देववत्। अहं विष्णुः अहं रुद्रः ब्रह्माहं देवराडहम् अहं यमश्च वरुणः चन्द्रोऽहं रविरप्यहम्। इति माली सुमाली च माल्यवांश्चैव राक्षसाः बाधन्ते समरोद्धर्षाः ये च तेषां पुरःसराः। तन्नो देवभयार्तानाम् अभयं दातुमर्हसि अशिवं वपुरास्थाय जहि वै देवकण्टकान्। इत्युक्तस्तु सुरैः सर्वैः कपर्दीनीललोहितः सुकेशं प्रति सापेक्षः प्राह देवगणान् प्रभुः। अहं तान् न हनिष्यामि मया वध्याहिते सुराः किन्तु मन्त्रं प्रदास्यामि यो वै तान्यहनिष्यति। एतमेव समुद्योगं पुरस्कृत्य महर्षयः गच्छध्वं शरणं विष्णुं हनिष्यति स तान् प्रभुः। ततस्तु जयशब्देन प्रतिनन्द्य महेश्वरं विष्णोः समीपमाजग्मुः निशाचरभयार्दिताः। शङ्खचक्रधरं देवं प्रणम्य बहुमान्य च ऊचुः सम्भ्रान्तवद्वाक्यं सुकेशतनयान् प्रति। सुकेशतनयैर्देव त्रिभिस्त्रेताग्निसन्निभैः आक्रम्य वरदानेन स्थानान्यपहृतानि नः। लङ्का नाम पुरी दुर्गा त्रिकूटशिखरे स्थिता तत्र स्थिताः प्रबाधन्ते सर्वान्नः क्षणदाचराः। सत्वमस्मद्धितार्थाय जहितान् मधुसूदन शरणं त्वां वयं प्राप्ताः गतिर्भव सुरेश्वर। चक्रकृत्तास्य कमलान् निवेदय यमाय वै भयेष्वभयदोऽस्माकं नान्योऽस्ति भवता विना। राक्षसान् समरे दुष्टान् सानुबन्धान् मदोद्धतान् नुदत्वं नो भयं देव
नीहारमिव भास्करः। इत्येवं दैवतैरुक्तः देवदेवो जनार्दनः अभयं भयदोरीणां दत्त्वा देवानुवाचः। सुकेशं राक्षसं जाने ईशानवरदर्पितं तांश्चास्य तनयान् जाने येषां ज्येष्ठः समाल्यवान्। तानहं समतिक्रान्तमर्यादान् राक्षसाधमान् निहनिष्यामि संक्रुद्धः सुराभवत विज्वराः। इत्युक्तास्ते सुराः सर्वे विष्णुना प्रभविष्णुना यथा वासं ययुर्हृष्टाः प्रशंसन्तो जनार्दनम्। विबुधानां समुद्योगं माल्यवांस्तु निशाचरः श्रुत्वा तौ भ्रातरौ वीरौ इदं वचनमब्रवीत्। अमरा ऋषयश्चैव संगम्य किल शङ्करम् अस्मद्वधं परीप्सन्तः इदं वचनमब्रुवन्। सुकेशतनया देव वरदानबलोद्धताः बाधन्ते स्मान् समुद्रुप्ताः घोररूपाः पदे पदे। राक्षसैरभिभूताः स्मः न शक्ताः स्म प्रजापते स्वेषु सद्मसु संस्थातुं भयात् तेषां दुरात्मनाम्। तदस्माकं हितार्थाय जहितांस्य त्रिलोचना राक्षसान् हुङ्कृतेनैव दह प्रदहतां वरा। इत्येवं त्रिदशैरुक्तः निशम्यान्धकसूदनः शिरः करञ्च धुन्वानः इदं वचनमब्रवीत्। अवध्या मम ते देवाः सुकेशतनयारणे मन्त्रं तु वः प्रदास्यामि यस्तान् वै निहनिष्यति। योऽसौ चक्रगदापाणिः पीतवासा जनार्दनः हरिर्नारायणः श्रीमान् शरणं तं प्रपद्यथ। हरादवाप्यते मन्त्रं कामारिम् अभिवाद्य च नारायणालयं प्राप्य तस्मै सर्वं निवेदयन्। ततो नारायणेनोक्ताः देवा इन्द्रपुरोगमाः सुरारींस्तान् हनिष्यामि सुरा भवत विज्वराः। देवानां भयभीतानां हरिणा राक्षसर्षभौ प्रतिज्ञातो वधोऽस्माकं चिन्त्यतां यदिह क्षमम्। हिरण्यकशिपोर्मृत्युः अन्येषां च सुरद्विषां नमुचिः कालनेमिश्च संह्रादो वीरसत्तमः। राधेयो बहुमायी च लोकपालोऽथ धार्मिकः यमलार्जुनौ च हार्दिक्यः शुम्भश्चैव निशुम्भकः। असुरा दानवाश्चैव सत्त्ववन्तो महाबलाः सर्वे समरमासाद्य न श्रूयन्ते पराजिताः। सर्वैः क्रतुशतैरिष्टं
सर्वे मायाविदस्तथा सर्वे सर्वास्त्रकुशलाः सर्वे शत्रुभयङ्कराः नारायणेन निहताः शतशोऽथ सहस्रशः एतज्ज्ञात्वा तु सर्वेषां क्षमं कर्तुमिहार्हथा ततः सुमाली माली च श्रुत्वा माल्यवतो वचः ऊचतुर्भ्रातरं ज्येष्ठं भगांशाविव वासवम् स्वधीतं दत्तमिष्टं चाप्यैश्वर्यं परिपालितम् आयुर्निरामयं प्राप्तं सुधर्मः प्रापितः पथि देवसागरमक्षोभ्यं शस्त्रैः समवगाह्य च जिताद्विषो ह्यप्रतिमाः तन्नो मृत्युकृतं भयम् नारायणश्च रुद्रश्च शक्रश्चापि यमस्तथा अस्माकं प्रमुखे स्थातुं सर्वे बिभ्यति सर्वदा विष्णोर्द्वेषस्य नास्त्येव कारणं राक्षसेश्वरा देवानामेव दोषेण विष्णोः प्रचलितं मनः तस्मादद्य समुद्युक्ताः सर्वसैन्यसमावृताः देवानेव जिघांसामः येभ्यो दोषः समुत्थितः एवं सम्मन्त्र्य बलिनः सर्वे सैन्यसमावृताः उद्योगं घोषयित्वा तु सर्वे नैरृतपुङ्गवाः युद्धाय निर्ययुः क्रुद्धाः जम्भवृत्रबला इव इति ते राम सम्मन्त्र्या सर्वोद्योगेन राक्षसाः युद्धाय निर्ययुः सर्वे महाकाया महाबलाः स्यन्दनैर्वारणैश्चैव हयैश्च करिसन्निभैः खरैर्गोभिरधोष्ट्रैश्च शिंसुमारैर्भुजङ्गमैः मकरैः कच्छपैर्मीनैः विहङ्गैर्गरुडोपमैः सिंहैर्व्याघ्रैर्वराहैश्च श्रुमरैश्च मरैरपि त्यक्त्वा लङ्कां गताः सर्वे राक्षसा बलगर्विताः प्रयाता देवलोकाय योद्धुं दैवतशत्रवः लङ्काविपर्ययं दृष्ट्वा यानि लङ्कालयान्यथा भूतानि भयदर्शीनि विमनस्कानि सर्वशः रथोत्तमैरुह्यमानाः शतशोऽथ सहस्रशः प्रयाता राक्षसास्तूर्णं देवलोकं प्रयत्नतः रक्षसामेव मार्गेण दैवतान्यपचक्रमुः भौमाश्चैवान्तरिक्षाश्च कालाग्नप्ता भयावहाः उत्पाता राक्षसेन्द्राणाम् अभावाय समुत्थिताः अस्थीनि मेघाववृषुः उष्णं शोणितमेव च वेलां समुद्राश्चोत्क्रान्ताः चेलुश्चाप्यथ भूधराः अट्टहासान् विमुञ्चन्तः
घननादसमस्वनाः वास्यन्तश्च शिवास्तत्र दारुणं घोरदर्शनाः सम्पतन्त्यथ भूतानि दृश्यन्ते च यथाक्रमम् गृध्रचक्रं महच्चात्र प्रज्वालोद्गारिभिर्मुखैः रक्षोगणस्योपरिष्टात् परिभ्रमति कालवत् कपोतारक्तपादाश्च शारिका विद्रुता ययुः काकावास्यन्ति तत्रैव बिडाला वै द्विपादयः उत्पातांस्तान् अनादृत्य राक्षसा बलगर्विताः यान्त्येव न निवर्तन्ते मृत्युपाशावपासिताः माल्यवांश्च माली च सुमहाबलाः आसन् पुरःसरास्तेषां क्रतूनामिव पावकाः माल्यवन्तं च ते सर्वे माल्यवन्तमिवाचलं निशाचरा ह्याश्रयन्ति धातारमिव देवताः तद्बलं राक्षसेन्द्राणां महाभ्रगणनादितं जयेप्सया देवलोकं ययौ मालिवसे स्थितम् राक्षसानां समुद्योगं तं तु नारायणः प्रभुः देवदूतादुपसृत्य चक्रे युद्धे तदा मनः ससज्जायुधतूणीरः वैनतेयोपरि स्थितः आसज्य कवचं दिव्यं सहस्रार्कसमद्युति आबध्य शिरसम्पूर्णे इषुधी विमले तदा श्रोणिसूत्रं च खड्गं च विमलं कमले क्षणः शङ्खचक्रगदाशार्ङ्गखड्गाख्यप्रवरायुधान् सुपर्णं गिरिसङ्काशं वैनतेयमथा स्थितः राक्षसानाम् अभावाय ययौ तूर्णतरं प्रभुः सुपर्णपृष्ठे स बभौ श्यामः पीताम्बरो हरिः काञ्चनस्य गिरेः शृङ्गे सतटितो यदो यथा ससिद्धदेवर्षिमहोरगैश्च गन्धर्वयक्षैरुपगीयमानः समाससादासुरसैन्यशत्रुः चक्रासि शार्ङ्गायुधशङ्खपाणिः सुपर्णपक्षानिलनुन्नपक्षं भ्रमत्पताकं प्रविकीर्णशस्त्रं चचाल तद्राक्षसराजसैन्यं चलोपलं नील इवाचलेन्द्रः ततः शरैः शोणितमांसरूषितैः युगान्तवैश्वानरतुल्यविग्रहैः निशाचराः सम्परिवार्य माधवम् वरायुधैर्निर्बिबिदुः सहस्रशः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षष्ठः सर्गः।